शिखरं सूर्यसङ्काशं व्यसीयत सहस्रदा व्यवसायं च तं भूत्वा सहोवाच महागिरिः। पुत्रेति मधुरां वाणीं मनः प्रह्लादयन्निव पितृव्यं चापि मां विद्धि सगायं मातरीस्वनः। मैनागमिति विख्यातं निवसन्तं महादधौ पक्षवन्दपुरा पुत्र बभूव पर्वतोत्तमः। सन्दधपृथिवीं चेरुर्पादमाना समन्दहत श्रुत्वा नगानां चरितं महेन्द्र पागशासनः। चिच्छेद भगवान् पक्षान् वज्रेणैक्षां सहस्रशः। अहं तु मोक्षितस्तास्मात् तव पित्रा महात्मना मारुतेन तदा वत्स प्रक्षिप्तोऽस्मि महार्णवे। रामस्य च मया साह्ये वर्तितव्यमरिन्दम। रामो धर्मभृतुं श्रेष्ठो महेन्द्र स मविक्रमः। एतरित्वा वचस्तस्य मैनाकस्य महात्मन कार्यमावेद्य दुःखेरुद्यतं च मनो मम। तेन चाहमनुज्ञातो मैनाकेन महात्मना स चाप्यन्तिर्दर्हितशैलो मानुषेण वपुष्मता। शरीरेण महाशैल सलैन च महादधौ उत्तमं जवमास्थाय शेषं पन्दानमास्थितः। ततोऽहं सुशिरं कालं वेगेनाप्य गमं पति।